ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां लिङ्गर्थानां बलवदनिष्ठ अननुबन्धित्व प्रतिसाध्यत्व इष्टसाधनत्वादीनां क्व अन्वयः इत्येवम् अंशः दृष्टः। कस्मिन् स्थले केषां भानं भवति न भवति, कस्मिन् स्थले केषां क्व अन्वयः भवति इत्येवमपि तत्र दृष्टमस्ति मूले। इदानीं तदेव व्याख्यानानुरोधेन दृश्यते। ननु लिङ्गर्थस्य समानपदोपात्तत्वप्रत्यासत्या तदर्थकृतौ अन्वयापत्तिः अतः आह अन्वयश्चेति। लिङ्गर्थः लिङ्पदेन बुध्यमानः अर्थः समानपदोपात्तत्वप्रत्यासत्य तदर्थकृतौ एव अन्वयापत्तिः इति। वस्तुतः तत्र समान अभिधान इदमस्ति। समानपदोपात्तत्वं नाम अत्र मीमांसाभाषायां समानपदोपात्तम् इत्यस्य अन्यः अर्थः, समान अभिधानश्रुतिः इति अन्यः अर्थः अस्ति। अतः अत्र तदर्थकृतौ अन्वयापत्तिः इति यदि दूषणं, तर्हि तत्र समान अभिधान श्रुतिः तत्र वक्तव्या अस्ति। तत्र समानपदोपात्तत्वम् इत्युक्तम् अत्र पदशब्देन वस्तुतः समानपदोपात्तश्रुतिः इति यत्र मीमांसकानां प्रसिद्धिः सा अत्र न ग्राह्या। पदं समानम् इत्येवम् अभिप्रायेण अत्र उक्तं। येन शक्तेन पदेन कृतेर्बोधः तेनैव शक्तेन पदेन लिङ्गर्थस्यापि बोधः अस्ति इति कृत्वा समानाभिधानश्रुतिर्वर्तते। अतः तादृशप्रत्यासक्तिः सामीप्यं वर्तते इति कृत्वा कृतौ एव लिङ्गर्थस्य अन्वयः भवतु इति शङ्कायाः अवकाशः अस्ति। अतः तदर्थकृतौ अन्वयापत्तिः अतः अन्वयश्चेति। कृतौ अन्वयः नास्ति, योग्यताबलात् धात्वर्थे एव अन्वयः। तदेव उक्तं योग्यताबलात्। यागादौ एव इष्टसाधनत्वादिसम्भवात्। कृतौ इष्टसाधनत्वं वक्तुं न शक्यते। साधनत्वं तत्र कृतिः चेष्टां द्वारीकृत्य एव किञ्चित् जनयितुं प्रभवति। तर्हि चेष्टाद्वारा अन्यथा सिद्धिः कृतेः स्यादिति। अतः इष्टसाधनत्वादिकं यागादौ वक्तुं शक्यते। त्रयाणामपि यागे अबाध्यतत्वमस्ति इत्येतदर्थं यागे अन्वयः वक्तुं शक्यते इत्येवम्। यागादावेव इत्येव शब्देन लिङ्गर्थकृतेर्व्यावृत्तिः। योग्यताबलात् धात्वर्थे यागादावेव। अत्र वस्तुतः मीमांसकानां लिङ्गर्थः ऋतौ अन्वेति तन्न तथा नास्ति। लिङ्गर्थः प्रवर्तन, सा प्रयोज्यत्वसम्बन्धेन ऋतौ अन्वेति इति उच्यते। तस्मात् अत्र एवकारः प्रयुक्तः, तत्र यागादावेव लिङ्गर्थस्य अन्वयः इत्येवम्। अतः एव शब्देन कृतेः व्यावृत्तिः क्रियते। लिङ्गर्थभूतकृतेः व्यावृत्तिः क्रियते यागादावेव, न तु कृतौ। निषेधवाक्येषु तदन्वयं निरूपयति नकलञ्जमिति। विधिवाक्ये धात्वर्थे एव त्रयाणाम् अन्वयः। निषेधवाक्ये को अन्वयः इति वक्तुं नकलञ्जं भक्षेदित्यादौ च नयर्थे अभावे इति पङ्क्तिरारब्धा। अतः नकलञ्जमिति। योग्यताबलादेवाः नयर्थे अभावे इत्येवम्। नयर्थे इत्यादौ च नयर्थे अभावे इति। नयर्थे अभावे इति कथम् उच्यते? अत्र यागादावन्वयः इत्यत्र हेतुः उक्तः आसीत् योग्यताबलादिति। तत्र नयर्थे अभावे अन्वयः इत्यत्र हेतुर्नोक्तः इति चेत् अत्रापि योग्यताबलमेव हेतुः अस्ति इति। अतः योग्यताबलादेव अयमर्थः उच्यमानः अस्ति। नयर्थे अभावे अन्वयः इत्यंशः उच्यमानः अस्ति।
लिङ्गः इष्टसाधनत्वाद्यर्थत्रये प्रत्येकं शक्तिस्वीकारादाः न त्रितयस्यापीति। नयर्थे अभावे अन्वयः उक्तः अस्ति। नयर्थे अभावे त्रयाणामप्यन्वयः अस्ति वा इति चेत् नास्ति, सोऽपि न त्रितयस्यापि। तत्र नयर्थे अभावे एकस्यैव अन्वयः बलवदनिष्ठ अननुबन्धित्वस्य इति अग्रे उच्यते। त्रितयस्यापि तत्र अन्वयो नास्ति इति, एकम् अन्वेति इतरद्वयं नान्वेति इति स्थितिः। इदं कदा वक्तुं शक्यते इति चेत् पृथक् पृथक् शक्तिरस्ति चेद् वक्तुं शक्यते। यद् एका शक्तिः स्यात् तर्हि अयम् एकः पदार्थः इति स्यात्। तथा सति एकत्र अन्वयः एकस्य एकत्र अन्वयः अपरस्य अन्यत्र अन्वयः इति यः अंशः सः उपपादितः न भवति। एका शक्तिः स्वीक्रियते चेत् एवं रीत्या उपपादनं कर्तुं न शक्यते। एका शक्तिः स्वीक्रियते चेत् किं भवति, विशिष्टविशिष्टावगाहि एकः बोधो भवति। तथा सति इदानीं घटत्वविशिष्टे घटे शक्तिरस्ति चेत् घटत्वम् एकत्र अन्वेति घटः अपरत्र अन्वेति इति यथा न भवति, तद्वत् कृतिसाध्यत्वविशिष्टे इष्टसाधनत्वविशिष्टबलपदनिष्ठाननुबन्धित्वे इत्येवं विशिष्टे शक्तिः स्वीक्रियते चेत् एकत्रैव अन्वयः स्यात्। एकस्य अंशस्य एकत्र अन्वयः, अपरस्य अंशस्य अन्यत्र अन्वयः इत्यंशः उपपादयितुं न शक्यते। अतः त्रितयस्यापि अन्वयः तत्र तेषां नेष्यते। केवलं नयर्थे अभावे एकः एव अंशः अन्वेति, इतरत् द्वयं नान्वेति। इदं कदा उपपादयितुं शक्यते इत्येतदुक्तम् इष्टसाधनत्वाद्यर्थत्रये प्रत्येकं शक्तिस्वीकारादाः न त्रितयस्य। एवं विभागः प्रत्येकं शक्तिस्वीकारे एव उपपद्यते, अन्यथा नोपपद्यते। अतः प्रत्येकमेव तत्र शक्तिस्वीकार्या इत्येवम्। अन्यथा नकलञ्जं भक्षयति तत्र श्रमः अस्ति। किमर्थं तत्र त्रितयस्याप्यन्वयो नास्ति? अस्तु, तत्र वस्तुतः एकम् एकत्र अन्वेति, अपरद्वयम् अन्यत्र अन्वेति। अत्र एतादृशविभागेन अन्वयः यः वर्तते सः त्रिषु शक्तिः स्वीक्रियते चेदेव उपपद्यते इत्युक्तं तद्भवतु। किमर्थं प्रत्येकम् अन्यत्र अन्यत्र अन्वयः उच्यते इति जिज्ञासा स्यात्। नयर्थाभावे तस्य वारणार्थं कलञ्जभक्षणस्य कृते इत्यादीनाम् अग्रे पङ्क्तिरस्ति, परन्तु इदानीं ग्रन्थे अस्य विवरणं क्रियते। नयर्थाभावे त्रितयस्यापि नान्वयः इत्यर्थः। त्रितयस्यापि न त्रितयस्य, सोऽपि न त्रितयस्यापि इत्यस्य नयर्थाभावे त्रितयस्यापि नान्वयः। किमर्थमेवं विभागेन उच्यते इत्यादि तत्र कलञ्जभक्षणस्य कृतिसाध्यत्वात् इष्टसाधनत्वाच्च एवं पङ्क्तिरस्ति। तत्र इष्टसाधनत्वाच्च इत्यस्य अंशस्य व्याख्यानं क्रियते। निषिद्धेऽपि कलञ्जभक्षणादौ तृप्त्यादिरूप इष्टसाधनत्वस्य कृतिसाध्यत्वस्य च सत्त्वेन तदभावस्य नया बोधने तद्वाक्यप्रामाण्य अनुपपत्तिः इति भावः। नयर्थे अभावे सर्वेषां लिङ्गर्थानाम् अन्वयः स्वीकर्तुं न शक्यते। किमर्थम्? यद्यपि कलञ्जभक्षणं निषिद्धं तथापि तत्र इष्टसाधनत्वम् अस्ति एव। इष्टसाधनत्वं वारयितुं न शक्यते। कीदृशमिष्टम् इति चेत् तृप्त्यादिरूपम् इष्टं। भोजनेन जायमाना या विजातीया तृप्तिरस्ति, तादृशविजातीयतृप्तिरूपं यदिष्टं तत् साधनत्वं कलञ्जभक्षणे अस्ति एव। अतः इष्टसाधनत्वं यदि अभावे अन्वेति तर्हि प्रतियोगितासम्बन्धेन अन्वेति इति वक्तव्यम्। तथा सति इष्टसाधनत्वाभावः इत्यंशः लभ्यते। अस्य इष्टसाधनत्वाभावस्य धात्वर्थादौ अन्वयः वक्तुं न शक्यते, यतोहि धात्वर्थे इष्टसाधनत्वमस्त्येव, इष्टसाधनत्वाभावः वक्तुं न शक्यते। कृतिसाध्यत्वस्य च सत्त्वेन अत्रापि पुनः धात्वर्थे कृतिसाध्यत्वमप्यस्ति एव। अतः कृतिसाध्यत्वाभावः इति वक्तुं न शक्यते, तदस्त्येव इति। अतः धात्वर्थस्य तत्र
इष्टसाधनत्वं कृतिसाध्यत्वम् अस्त्येवेति कृत्वा तयोः अर्थयोः अभावे अन्वयः वक्तुं न शक्यते। अतः सत्त्वेन तदभावस्य नया बोधने तद्वाक्यप्रामाण्य अनुपपत्तिः। अतः इष्टसाधनत्वस्य कृतिसाध्यत्वस्य च अभावः बुध्येत यदि तयोः नयर्थे अभावे अन्वयः उक्तश्चेत्। नया तदभावः यदि उच्यते तद्वाक्यस्य प्रामाण्यमेव वक्तुं न शक्यते। तो हि बाधितार्थ प्रतिपादकत्वं वाक्यस्य स्यात् इत्येवम्। अनन्तरं बलवदनिष्ठ अपि तु बलवदनिष्ठ अननुबन्धित्वस्यैव इति पङ्क्तिरस्ति तदुच्यते बलवदनिष्ठ अननुबन्धित्वस्यैवेति। तस्य तत्र अन्वये तस्यैव अभावः बलवदनिष्ठनरकाद्यनुबन्धिनि तत्तत्कर्मणि अबाधितः बोध्यते इति तत्प्रामाण्योपपत्तिः इति भावः। यदि बलवदनिष्ठ अननुबन्धित्वस्य तत्र अन्वयः नयर्थे अभावे अन्वयः यदि स्वीक्रियते तर्हि तस्यैव अभावः बलवदनिष्ठ नरकरूप अनुबन्धित्व नरकरूप अनुबन्धित्वमिति न बलवदनिष्ठरूपं यद् नरकं तदनुबन्धित्वमेव तत्तत्कर्मणि बोध्यते। अतः अनुबन्धिनि तत्तत्कर्मणि अबाधितः बोध्यते तस्यैव अभावः। नाम बलवदनिष्ठ अननुबन्धित्वस्य अभावः नाम बलवदनिष्ठ अनुबन्धित्वं नाम बलवदनिष्ठं नरकं तदनुबन्धित्वं नाम तज्जनकम्। इदम् अभावः धात्वर्थे अन्वेति चेत् बलवदनिष्ठ अननुबन्धित्वा भाववान् धात्वर्थः इति भवति। वस्तुतः तत्कर्म नरकजनकमेव अस्ति इति कृत्वा तादृश अनुबन्धित्वमेव तत्र कर्मणि बोध्यते। अयम् अंशः अबाधितः अस्ति इति कृत्वा तत्र प्रामाण्यमुपपादयितुं शक्यते इति कृत्वा बलवदनिष्ठ अननुबन्धित्वस्यैव तत्र बोधः स्वीक्रियते तदेतदः अत एव तस्मिन् बलवदनिष्ठ अननुबन्धित्वा भावः बलवदनिष्ठ अनुबन्धित्वं निषेधेन बोध्यते इति कारणाभावात् तत्र अप्रवृत्तिः इति पङ्क्तिरारब्धा। अत एवेति इत्यस्य कः अर्थः तावन्मात्रस्यैव तत्र अन्वयस्वीकारादेव नयर्थे अभावे बलवदनिष्ठ अननुबन्धित्वस्य एव अन्वयः स्वीक्रियते चेदेव अप्रवृत्तिः उपपादयितुं शक्यते। तस्मिन् कलञ्जभक्षणादौ इत्येवम्। अत एव तस्मिन् बलवदनिष्ठ अननुबन्धित्वाभावः इति तस्मिन् इति कलञ्जभक्षणादौ इत्येवम्। निषेध्ये बलवदनिष्ठ अननुबन्धित्वाभावः इति बलवदनिष्ठ अननुबन्धित्वस्य लिङर्थस्य नयर्थाभावे अन्वयात् तदभावबोधसिद्धिः। अत्र बलवदनिष्ठ अननुबन्धित्वाभावः निषेधेन बोध्यते इत्युक्तम्। कथम् इति जिज्ञासा भवति इति कृत्वा उक्तम्। अत्र बलवदनिष्ठ अननुबन्धित्वस्य लिङर्थस्य नयर्थे अभावे अन्वयः स्वीकृतः तदपि प्रतियोगितासम्बन्धेन अन्वयः स्वीकृतः तथा सति अननुबन्धित्वाभावः इत्यंशः तत्र बोधितो भवति इत्येवम्। तत्फलितार्थमाह बलवदनिष्ठ अनुबन्धित्वमिति अत्र उक्तं बलवदनिष्ठ अनुबन्धित्वं निषेधेन बोध्यते इति बलवदनिष्ठ अनुबन्धित्वस्य बलवदनिष्ठ अनुबन्धित्वमिति कारणाभावात् तत्र अप्रवृत्तिः इति पङ्क्तिरस्ति कारणाभावात् तत्र अप्रवृत्तिः बलवदनिष्ठ अननुबन्धित्वज्ञानरूपकारणाभावात्। किमर्थं प्रतिबन्धकं ज्ञानमत्र सम्पादितमस्ति बलवदनिष्ठ अनुबन्धित्वज्ञानमिति तद्वत्ता निश्चयः वर्तते चेत् तदभाववत्ता निश्चयो न भवति। अतः तद्वत्ता निश्चयः अत्र सम्पादितः। अतः बलवदनिष्ठ अननुबन्धित्व रूप तदभावनिश्चयः अभाववत्ता निश्चयो न भवति इति कृत्वा कारणं किञ्चित् नास्ति इति तत्र प्रवृत्तिर्न भवति इति कारणाभावात् बलवदनिष्ठ अननुबन्धित्वरूपज्ञानरूपकारणाभावात् प्रकृतार्थमाह तस्य च अधर्मत्वम् इति। आहत्य किं साधितं भवति इति चेत् कलञ्जभक्षणस्य अधर्मत्वं साधितं भवति। तस्य नाम कलञ्जभक्षणस्य
धर्मत्वमिति यागादेर्धर्मत्वम् इति पङ्क्तिरस्ति तत्र उच्यते लिङ्गर्थस्य इष्टसाधनत्वस्य धात्वर्थे यागादौ अन्वयेन यागगतश्रेयस्साधनताकत्वस्य वेदबोधितत्वात् तस्य तत्त्वम् इति भावः यागादेः धर्मत्वं कथम् इति चेत् लिङ्गर्थः इष्टसाधनत्वं तत्र तस्य धात्वर्थे यागादावन्वयः अस्ति इति कृत्वा यागगतं यत् श्रेयस्साधनताकत्वं तद्वेदेन बोधितमस्ति इति कृत्वा तस्य धर्मत्वं वक्तुं शक्यते यागस्य धर्मत्वं वेदेनैव बोधितम् इत्येवं वक्तुं शक्यते इत्येव श्येनादौ बलवदनिष्ठ अननुबन्धित्वस्य बाधितत्वात् तद् अतिरिक्त अर्थद्वयस्यैव अन्वयः इत्याह श्येनादाविति श्येनादौ च कृतिसाध्यत्व इष्टसाधनत्वयोरेव अन्वयः इति पङ्क्तिः तत्र किमर्थं बलवदनिष्ठाननुबन्धित्वस्य तत्र धात्वरथे अन्वयः न स्वीक्रियते इत्यत्र हेतुरुक्तः बलवदनिष्ठ अननुबन्धित्वस्य बाधितत्वात् अयमंशः श्येनयागे बाधितः अस्ति इति कृत्वा तस्य अन्वयः तत्र न स्वीक्रियते तदतिरिक्त अर्थद्वयस्यैव अन्वयः तदतिरिक्त अर्थद्वयम् इष्टसाधनत्वं कृतसाध्यत्वम् इति अनयोरेव अन्वयः स्वीक्रियते श्येनादौ इति तत्र श्येन शब्देन किं ग्राह्यमिति चेत् श्येनेन अभिचरन् यजेत इत्यादावित्यर्थः श्येनचितिः इत्यादि अपि गृह्येत अतः उक्तं श्येनेन अभिचरन् यजेत इति वाक्यविहितयागे श्येनशब्दस्तद्व्यपदेशात् कर्मनामधेयम् अत्र श्येनशब्दः वस्तुतः शक्त्या पक्षिविशेषपरः अस्ति पक्षिविशेषः श्येनशब्देन उच्यते तादृशश्येनशब्दः अत्र यागबोधकः अस्ति तत्र किं प्रमाणम् इति एतदुक्तं तद्व्यपदेशात् व्यपदेशः तादृश उपमानकथनमस्ति उपमान यथा श्येनः निपत्य आदत्ते एवमयं द्विषन्तं भ्रातृव्यं निपत्य आदत्ते इत्यर्थवादे श्येनपक्षिणा सह उपमानकथनमस्ति सादृश्यकथनमस्ति इति कृत्वा तद्व्यपदेशात् तादृशव्यपदेशः अस्ति इति कृत्वा अत्र श्येनशब्दः यागपरः गौण्ययागपरः वर्तते अतः कर्मनामधेयमेव श्येनशब्दः इत्येवम् प्रमाणान्तरेण तत्फलस्य अभिचारस्य इत्येवम् अग्रे उक्तमस्ति प्रमाणान्तरेण इत्यस्य उच्यते प्रमाणान्तरेण अभिचारमहीनञ्च त्रिभिः कृच्छ्रैर्व्यपोहति इति प्रायश्चित्तबोधक स्मृतिरूपप्रमाणान्तरेण किं तत् प्रमाणम् इति चेत् अभिचारमहीनञ्च त्रिभिः कृच्छ्रैर्व्यपोहति अभिचारः यद्यनुष्ठीयते अहीनस्य अनुष्ठानं यदि क्रियते तर्हि कृच्छ्रत्रयेण दोषस्य अपनयनं कर्तुं शक्यते इत्येवम् अस्य श्लोकस्य अर्थः अभिचारो नाम कः इति पूर्वं ज्ञायते एव धर्मलक्षणविचारे दृष्टमस्ति अस्माभिः हिंसा मरणानुकूलव्यापारः अभिचारः इत्युच्यते विजातीयव्यापारः अभिचारः इत्युच्यते अहीनशब्दस्य यागविशेषः अर्थः द्विरात्रप्रभृति द्वादशरात्रपर्यन्तं ये यागाः वर्तन्ते ते अहीनशब्दबोध्याः भवन्ति अतः तादृश अहीनानुष्ठानं यदि क्रियते द्विरात्रप्रभृति द्वादशरात्रपर्यन्तं यागानाम् अनुष्ठानं यदि क्रियते तर्हि अपि दोषः अस्ति इति कृत्वा प्रायश्चित्तविधानम् अनेन श्लोकेन कृतं त्रिभिः कृच्छ्रैर्व्यपोहति तस्य दोषस्य न यत् व्यपोहति नाम तादृशकृच्छ्रानुष्ठानेन दोषवारणं सम्पादयति इत्येवम् यस्मादेवं प्रायश्चित्ताम्नानमस्ति तस्मात् अभिचारेण अहीनेन च दोषः कश्चन जायते पापं किञ्चित् जायते इत्युन्नयनं कर्तुं शक्यते अतः एतादृशप्रायश्चित्तविध्यन्यथानुपपत्त्यैव तत्र तदनुष्ठाने सति दोषः अस्ति
इति नरकसाधनत्वम् अस्ति इत्यवगन्तुं शक्यते प्रमाणान्तरेण। अत्र इदम् एकं प्रमाणं प्रदर्शितं माहिंस्यात् सर्वभूतानि इत्यपि वक्तुं शक्यते, वैदिकं प्रमाणं वक्तुं शक्यते। यतोहि अभिचारः नाम हिंसा, माहिंस्यात् सर्वभूतानि इत्यनेन हिंसायाः कण्ठतः एव निषेधः अस्ति इति कृत्वा तादृशनिषेधेन नरकसाधनत्वं तत्र अवगतमेव अस्ति प्रमाणान्तरेण इत्येव। अतः प्रकृते अभिचारमहीनं च त्रिभिः कृच्छ्रैर्व्यपोहति इति प्रायश्चित्तबोधक स्मृतिरूपप्रमाणान्तरेण नरकसाधनत्वम् अवगतम्। यद्वा प्रमाणान्तरेण माहिंस्यात् सर्वभूतानि इति श्रुतिरूपप्रमाणेन वा भवतु। उक्तरीत्या पूर्वं स्मृतिरूपप्रमाणं प्रदर्शितं, यद्वा इति पक्षे श्रुतिरूपप्रमाणं प्रदर्श्यते। अतः तस्य बलवदनिष्ठ अनुबन्धित्वज्ञानात् अतस्तत्र नास्तिकानाम् अप्रवृत्तिः इत्याहुः इति। अतः इति शब्दस्य बलवदनिष्ठ अनुबन्धित्वज्ञानं यस्मादस्ति तस्मादेव तत्र नास्तिकानां श्येनयागादौ अप्रवृत्तिः इति। क्व अप्रवृत्तिः इत्यंशः मूलेनोक्तः, अतः उक्तं श्येनादौ अप्रवृत्तिः इत्येवम्। एवम् आहत्य लिङ्गर्थस्य को अन्वयः भवति? सर्वत्र धात्वर्थेव अन्वयो वा इति चेन्न निषेधेषु अन्यत्राप्यन्वयो भवति। अनन्तरं क्वचित् कस्यचिदर्थस्य भानमेव न स्वीक्रियते इत्येवमपि अंशः तत्र निरूपितः अस्ति। तदुत्तरकाले इत्याहुः इति पर्यन्तं तार्किकमतस्य अनुवादः कृतः। तस्य इदानीं खण्डनं भिधीयते। आहुः इत्यादौ अस्वारस्यमस्ति, तद् अत्र उद्भाव्यते। तन्न शक्तित्रयकल्पने गौरवात् बलवदनिष्ठ अननुबन्धित्व शक्तित्रयकल्पने गौरवात्। इदानीं त्रिषु प्रत्येकं शक्तिः इत्येव वक्तव्यं भवति। अन्यथा पृथक् पृथक् शक्तिः यदि न स्वीक्रियते, विशिष्टे एका एव शक्तिः स्वीक्रियते चेत् विनिगमनाविरहः अस्त्येव। किञ्च इदानीं यथा उपपादितं श्येनयागे एकस्य अन्वयः न भवति, नयर्थे एकस्यैव अन्वयो भवति, इतरयोः अन्वयः न भवति इत्यंशः साधयितुं न शक्यते। एका एव शक्तिरस्ति चेत् किं साधयितुं न शक्यते। अतः भिन्ना भिन्ना शक्तिः अवश्यं स्वीकार्य तथा सति शक्तित्रयकल्पनं भवति इति कृत्वा गौरवम् अस्ति एव। त्रिषु भिन्ना भिन्ना शक्तिः स्वीक्रियते इत्येव गौरवमस्ति। किञ्च अन्यदपि उपपाद्यते। त्रिषु शक्तिः या कल्पिता, एतादृशशक्तिकल्पने युक्तिः का आसीत् इति चेत् लिङ्गादिशब्दश्रवणोत्तरकाले प्रवृत्तिर्दृश्यते, तर्हि प्रवृत्तिसामग्रीजनने लिङ्गर्थस्य उपयोगः वक्तव्यः। प्रवृत्तिसामग्री का इति चेत् ज्ञानपर्यन्तं गतम्, इच्छायां वक्तुं न शक्यते। ज्ञानं त्रितयविषयकज्ञानम् अत्यन्तम् आवश्यकम् इति तैः उक्तं। तत्र बलवदनिष्ठ अननुबन्धित्वज्ञानमप्यपेक्षते इत्यंशः निरूपितः आसीत्। इदानीमेतैः किमुच्यते? बलवदनिष्ठ अननुबन्धित्वज्ञानस्य प्रवृत्तिं प्रति कारणत्वमेव मास्तु इत्येवम् उच्यते। अत्र बलवदनिष्ठ अननुबन्धित्वज्ञानाभावेपि बलवदनिष्ठ अनुबन्धित्वज्ञान अभावमात्रेण इष्टसाधनताज्ञानादिनैव प्रवृत्तेः आनुभविकत्वाच्च गौरवमस्त्येव। इदञ्च गौरवं तत्र लिङ्गादिशब्दश्रवणोत्तरकाले प्रवृत्तिदर्शनादित्यादि पूर्वोक्तहेतुद्वारा प्रामाणिकमेव इत्यदि उच्यते, तर्हि तदपि न, तत्रापि त्रितयं ज्ञानं कारणमिति न इति दूषणान्तरमुच्यते। बलवदनिष्ठ अननुबन्धित्वज्ञानं कारणमित्युक्तम्। इदानीं किमुच्यते? तादृशज्ञानं नास्ति चेदपि चलति इत्युच्यते। वस्तुतः एतज्ज्ञानं नास्ति चेत् मधुविषसम्पृक्त अन्नभोजने प्रवृत्तिर्न भवति। किमर्थं? बलवदनिष्ठ अननुबन्धित्वज्ञानं नास्ति। अतः तत्र
प्रवृत्ति किमर्थं न भवति, कारणं कार्यं किमर्थं न जायते इति चेत् किञ्चित् कारणं नास्ति इति वक्तव्यं। बलवदनिष्ठ अननुबन्धित्वज्ञानं कारणम् इति स्वीकृत्य तदत्र नास्ति, अतः वारयितुं शक्यते इत्यंशः निरूपितः। परन्तु इदानीं एतैः किमुच्यते, एतादृशज्ञानं मास्त्वेव, बलवदनिष्ठ अननुबन्धित्वज्ञानं मास्तु, तदभावेपि अस्माभिः सर्वम् उपपादयितुं शक्यते। बलवदनिष्ठ अनुबन्धित्वज्ञान अभावः भवति। कारणं बलवदनिष्ठ अननुबन्धित्वज्ञानं कारणमिति मास्तु, अपि तु बलवदनिष्ठ अनुबन्धित्वज्ञानस्य अभावः कारणम् इति वक्तुं शक्यते। नाम बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रतिबन्धकं, तदभावः प्रवृत्तिं प्रति कारणमिति भवतु। तादृश अभावमात्रेण इष्टसाधनताज्ञानादिनैव, नाम इष्टसाधनताज्ञानं कृतिसाध्यताज्ञानमित्येतज्ज्ञानद्वयं भवतु, बलवदनिष्ठ अनुबन्धित्वज्ञानस्य अभावः भवतु इत्येवम्। अभावः प्रतिबन्धकाभावविधया कारणम् इति एतादृशसामग्र्यैव प्रवृत्तेः आनुभविकत्वाच्च। अतः तत्र प्रवृत्तेः उत्पत्तिः वक्तुं शक्यते इत्यनुभवसिद्धम्। अतः बलवदनिष्ठ अननुबन्धित्वज्ञानस्य तत्र अपेक्षा नास्ति इत्यंशः अत्र द्योतितो भवति। अतः बलवदनिष्ठ अननुबन्धित्वे शक्तिस्वीकारः व्यर्थः एव इत्यंशः अत्र उक्तः। अतः बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रतिबन्धकं, तदभावश्च स्वरूपसन्नेव कारणम्। इदं कर्म बलवत् अनिष्टं जनयति इति यदि ज्ञानमस्ति, पुरुषाः तत्र नैव प्रवर्तन्ते। इदं मम अनिष्टं जनयति इति ज्ञानस्य सद्भावे पुरुषाणां प्रवृत्तिर्न भवति। उदाहरणार्थं मधुविषसम्पृक्तान्नभोजने एव अस्माभिः द्रष्टुं शक्यते, तत्र अप्रवृत्तिः प्रवृत्त्यभावः सम्पादनीयः। अतः बलवदनिष्ठ अननुबन्धित्वज्ञानं कारणमिति तैः उक्तमासीत्। इदानीं किमुच्यते, तत्र बलवदनिष्ठ अननुबन्धित्वज्ञानमिति मास्त्वेव कारणत्वेन, अपि तु बलवदनिष्ठ अनुबन्धित्वज्ञानमस्ति। कः अर्थः? बलवदनिष्ठ अनुबन्धित्व, इदं विषभोजनं बलवदनिष्टं जनयति इति ज्ञानमस्ति, मम मरणं जनयति इति ज्ञानमस्ति। तादृशज्ञानं प्रवृत्तिं प्रति प्रतिबन्धकमस्ति। मरणं जनयति इति यदि ज्ञानं भवति, अनेन कर्मणा एतत् कर्म अनुष्ठानं क्रियते चेत्, कर्म अनुष्ठानं नाम एतस्य कर्मणः अनुष्ठानं क्रियते चेत्, तर्हि मम मरणं भवति इति यदि पुरुषः जानाति, तर्हि सः नैव अनुष्ठानं करोति। अतः अनुबन्धित्वज्ञानमेव तत्र प्रतिबन्धकमस्ति। प्रतिबन्धकवशादेव तत्र प्रवृत्तिर्न भवति इति वक्तुं शक्यते। अतः अननुबन्धित्वज्ञानं कारणमिति वक्तव्यस्य अपेक्षा नास्ति। तदभावश्च स्वरूपसन्नेव कारणम्। तदभावः नाम प्रतिबन्धकस्य अभावः, बलवदनिष्ठ अनुबन्धित्वज्ञानस्य अभावः स्वरूपसन्नेव कारणम्। अयमेकः अंशः। प्रतिबन्धकाभावः सर्वत्र स्वरूपसत्कारणमस्ति, विद्यमानं सत्कारणमस्ति। प्रतिबन्धकाभावः अस्माभिर्ज्ञातव्यः इति नास्ति निर्बन्धः, सः अस्ति चेत् कार्यं भवति इत्येवम्। अतः तदभावश्च स्वरूपसन्नेव कारणम्। अत्र अयम् अंशः एकः अवलोकनीयः। अयम् अस्ति मीमांसाग्रन्थः। अभावः कारणम् इति अत्र उक्तमस्ति। अत्र खण्डदेवमते अभावस्य कारणत्वं स्वीक्रियते एव, तत्र शमः नास्ति। वस्तुतः इदं नैयायिकमतखण्डनपरः ग्रन्थः अस्ति। अयं ग्रन्थः नैयायिकमतखण्डनपरः अस्ति। अतः नैयायिकैः किं स्वीक्रियते इति, अभावः स्वरूपसत्कारणमित्येव नैयायिकैः स्वीक्रियते, प्रतिबन्धकाभावः।
अतः नैयायिकमते प्रविश्य इदमुक्तम् इत्यपि वक्तुं शक्यते। परन्तु तथा पूज्यपादानां मते नास्ति। अभावस्यापि कारणत्वं स्वीकर्तुं शक्यते। अनुपलब्धिः अभावः कारणं ज्ञानं प्रति तस्य कारणत्वं स्वीकृतमेव अस्ति। अतः तत्र अभावस्यापि कारणत्वम् इष्यते एव इति तस्मात् अभावः स्वरूपसन्नेव कारणमिति नवीनानां मते वक्तुं शक्यते। अन्यथा प्राचीनानाम् अभावस्य कारणत्वं नेष्यते इत्येवं मतमस्ति इति। अतः मीमांसकाः कथम् एवं वक्तुं प्रभवन्ति इति चेत् पूज्यपादानां मते एवं युज्यते इति। अतः अभावः विद्यमानमेव सत्कारणमस्ति। अतश्च तत्र इच्छावदेव लिङ्गादेः अनुपयोगात् न तस्य तद्वाच्यत्वम्। स्वरूपसत्कारणम् इति यदि आगतं तर्हि लिङ्गादि शब्दानां तत्र उपयोगः कल्पयितुं न शक्यते। यथा पूर्वं चिकीर्षा स्थले उक्तमासीत्। चिकीर्षा स्वरूपसत्कारणमस्ति इति कृत्वा चिकीर्षा यां लिङ्गः शक्तिः इत्येवं वक्तुं न शक्यते। शक्तिः यदि स्वीक्रियते तर्हि तद् ज्ञानं वक्तव्यं भविष्यति। यतोहि पदार्थोपस्थितिः भविष्यति। शक्तिज्ञानादनन्तरं पदार्थोपस्थितिर्भविष्यति। नाम तद्विषयकज्ञानं भवति। परन्तु चिकीर्षायाः ज्ञानं न कारणं, चिकीर्षा एव कारणमस्ति इति कृत्वा चिकीर्षायां शक्तिः न स्वीकृता। तद्वत् अभावस्य ज्ञानं कारणम् अपेक्षते। प्रतिबन्धकाभावस्य ज्ञानं कारणमिति तु मतं नास्ति। यदि प्रतिबन्धकाभावे शक्तिः स्वीकृता स्यात् तर्हि प्रतिबन्धकाभावः पदार्थोपस्थितो विषयः इति वक्तव्यं। तर्हि ज्ञायमानः सः भवति, तस्य ज्ञायमानत्वेन कारणत्वमेव नास्ति, विद्यमानं सदेव तत्कारणमस्ति इति। अतः इच्छावदेव लिङ्गादेरनुपयोगात् चिकीर्षारूपिणी या इच्छा अस्ति तत्र यथा लिङ्गादेरनुपयोगः तद्वदत्र बलवदनिष्ठ अननुबन्धित्व ज्ञानाभावेऽपि लिङ्गादेः उपयोगः कल्पयितुं न शक्यते इति न तस्य तद्वाच्यत्वम्। अतः बलवदनिष्ठ अननुबन्धित्वज्ञानाभावे लिङ्गादेः शक्तिः इत्यपि न भवति। बलवदनिष्ठ अननुबन्धित्वे लिङ्गादेः शक्तिः इत्यपि वक्तव्यस्य अपेक्षा नास्ति। तज्ज्ञानं कारणमित्येव नाङ्गीक्रियते। अतः अत्र एकः अंशः निराकृतो भवति। वस्तुतः अंशद्वयम् उक्तमस्त्र शक्तित्रयकल्पने गौरवमिति एकं दूषणम्, अंशत्रयं न दूषणत्रयं। गौरवापादनमेकं कृतं। द्वितीयम् एका या शक्तिः स्वीकृता सस्याः अपेक्षा एव नास्ति। तत्र तदीयज्ञानं यदि कारणं स्यात् चेत् भवता शक्तिः तत्र स्वीकर्तुं शक्यते। तज्ज्ञानस्य कारणत्वमेव न स्वीक्रियते इत्येव अंशः अत्र निरूपितः। इदानीं तस्य व्याख्यानं तार्किकमतं दूषयति तन्न इति। एतावता तार्किकमतस्य अनुवादः कृतः आसीत् पूर्वम् अप्रवृत्तिः इत्याहुः इति पर्यन्तं। तस्य दूषणार्थम् इयं पङ्क्तिरारब्धा तन्नेति। गौरवादिति त्वन्मतरीत्यापि त्रितये शक्तिर्न कल्प्य बलवदनिष्ठ अननुबन्धित्वरूप अर्थपरित्यागेन इतरार्थद्वये शक्तिस्वीकारेऽपि क्षतिविरहात् इत्याशयः तदेव उपपादयति बलवदनिष्ठ अनुबन्धित्वेति। तत्र गौरवं मीमांसा मतानुरोधेन गौरवम् इति गौरवापादनं न क्रियते। नैयायिकमताभिप्रायेणैव भवन्मते प्रविश्यैव अस्माभिः गौरवापादनं क्रियते। भवद्रीत्या भवद्युक्तिरीत्यैव अस्माभिरत्र गौरवमापाद्यमानमस्ति। त्वन्मतरीत्यापि त्रितये शक्तिर्न कल्प्य भवन्मतरीत्यैव तत्र निरूपणं क्रियते। भवन्मतरीत्यैव नाम भवद्युक्तिमादायैव, अस्मदीययुक्तिमादाय भवतां खण्डनमिति न, भवदीययुक्तिमादाय एव भवतां खण्डनं क्रियते इति। अतः त्रितये शक्तिर्न कल्प्य बलवदनिष्ठ अननुबन्धित्वरूप अर्थपरित्यागेन इतरार्थद्वये शक्तिस्वीकारेऽपि क्षतिविरहात्। इदानीम् उक्तरीत्या यत्र प्रवृत्तिः उपपादयितुं शक्यते तत्र बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः अस्ति इति वक्तव्यं। यत्र प्रवृत्तिर्नेष्यते तत्र बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रतिबन्धकमस्ति इति उक्त्वापि
यदि व्यवस्था प्रतिपादयितुं शक्यते अन्वयः व्यतिरेकः अन्वयसहचारः व्यतिरेकसहचारः इति सर्वम् उपपादयितुं शक्यते तर्हि अत्र बलवदनिष्ठ अननुबन्धित्वे शक्तिस्वीकारः अत्यन्तम् अनपेक्षितः अतः तद् विरहेपि क्षतिविरहात् ईषदपि श्रमः नास्ति तदेव उपपादयति बलवदनिष्ठ अनुबन्धित्वेपि बलवदनिष्ठ अनुबन्धित्वज्ञानभावमात्रेण इत्यादि इष्टसाधनता ज्ञानादिनैवेति आदिना कृतिसाध्यत्वस्य ग्रहणम् इष्टसाधनता ज्ञानं कृतिसाध्यता ज्ञानम् एतैरेव प्रवृत्तिरानुभविकत्वाच्च बलवदनिष्ठ अनुबन्धित्वज्ञानाभावश्च इत्येव आदिना कृतिसाध्यत्वस्य ग्रहणम् एव शब्देन बलवदनिष्ठ अननुबन्धित्वस्य व्यावृत्तिः इत्यादिनैव इत्यनेन सामग्र्यां प्रवृत्तिसामग्र्यां बलवदनिष्ठ अननुबन्धित्वज्ञानस्य अपेक्षा नास्ति इत्यंशः द्योतितो भवति इति अत्र एव शब्देन बलवदनिष्ठ अननुबन्धित्वस्य व्यावृत्तिः इत्यपेक्षया अननुबन्धित्वज्ञानस्य व्यावृत्तिः इत्युच्यते चेत् समीचीनं भवति इति अतः तावन्मात्रेण प्रवृत्तेः सिद्धत्वात् तावन्मात्रेण इष्टसाधनताज्ञानं कृतसाध्यत्वज्ञानं बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः तावन्मात्रेणैव प्रवृत्तिः अत्र वक्तुं शक्यते कारणमिति तथा च बलवदनिष्ठ अननुबन्धित्वज्ञानं न प्रवृत्तौ कारणं बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रवृत्तिप्रतिबन्धकं तदभावः स्वरूपसन्नेव प्रवृत्तो कारणमिति भावः तदभावश्च स्वरूपसन्नेव कारणमिति पङ्क्तिः अत्र कारणमिति पदम् उद्धृत्य अत्र उच्यते बलवदनिष्ठ अननुबन्धित्वज्ञानस्य प्रवृत्तिं प्रति कारणत्व अङ्गीकारः अनपेक्षितः एव पूर्वोक्तरीत्या बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रवृत्तिप्रतिबन्धकम् इदं मम अनिष्टं जनयति इति ज्ञानमस्ति चेत् प्रवृत्तेः प्रतिबन्धो जायते तदभावः स्वरूपसन्नेव प्रवृत्तौ कारणं बलवदनिष्ठ अनुबन्धित्वज्ञानरूपं यत् प्रतिबन्धकं तदभावः स्वरूपसन्नेव प्रवृत्तौ कारणं भवति अस्तु एतावता किमुक्तं भवति इति ततः किमायातम् इत्यत आह अतश्चेति तस्य स्वरूपसतः कारणत्वादित्यर्थः एवं अनुबन्धित्वज्ञानं प्रतिबन्धकं तदभावः स्वरूपसत्कारणम् इत्येतादृशनिरूपणेन किमागतम् इति तत्र शक्तिः अनपेक्षिता इत्यंशः द्योतते तस्य अतः इति शब्दस्य कः अर्थः इति तस्य स्वरूपसतः कारणत्वादित्यर्थः अभावस्य स्वरूपसत्कारणत्वाङ्गीकारात् तत्र तादृशज्ञानाभावे तश्च तत्र इच्छावदेव तत्र नाम तादृशज्ञानाभावे नाम बलवदनिष्ठ अनुबन्धित्वज्ञानाभावे इच्छावदेव इच्छायामिव न तादृशज्ञान भावप्रतिपादनाय लिङ्गादिः प्रयुज्यते स्वरूपेण सतैव तेन प्रवृत्तिसम्भवे तज्ज्ञापकलिङ्गादेः अनुपयोगः एव इति भावः यथा इच्छायां इच्छायां शक्तिः न स्वीक्रियते यतोहि इच्छायाः ज्ञानम् अपेक्षते इति नास्ति तद्वदेव अत्रापि इच्छायामिव न तादृश अभावज्ञानप्रतिपादनाय इति अपेक्षते अत्र ईषद् अन्यथा जातमस्ति तादृशज्ञानभावप्रतिपादनाय इति न तादृश अभावज्ञानप्रतिपादनाय लिङ्गादिः न प्रयुज्यते यथा इच्छाज्ञान प्रतिपादनाय लिङ्गादिः न प्रयुज्यते तद्वत् तादृश अभावज्ञानं नाम बलवदनिष्ठ अनुबन्धित्व क्षन्तव्यः अभावज्ञानमिति न बलवदनिष्ठ अनुबन्धित्वज्ञानस्य अभावस्य ज्ञानमित्येवं वक्तव्यं भवति अत्र तादृशज्ञानाभावज्ञानप्रतिपादनाय इति पङ्क्तिः स्यात् अत्र ईषद्दोषः अस्ति अस्तु तादृश अभावज्ञानमित्यपि वक्तुं शक्यते अभावः स्वरूपसत्कारणं तज्ज्ञानप्रतिपादनाय लिङ्गादिः न प्रयुज्यते किमर्थं स्वरूपेण सतैव तेन प्रवृत्तिसम्भवे अभावः स्वरूपसद्देव कारणमिति अतः प्रवृत्तिसम्भवे
तज्ज्ञापकलिङ्गादेः अनुपयोगः एव। अतः तद्विषयकज्ञानजनकः लिङ् शब्दः भवति इत्यादि निरूपणम् अत्यन्तम् अनपेक्षितम्। अतः तत्र लिङ्गादेः अनुपयोगः एव इति भावः। तदेतदाह लिङ्गादेः अनुपयोगात्, तत्र लिङ्गादेः उपयोगः एव नास्ति। न तस्य तद्वाच्यत्वं, तस्य बलवदनिष्ठ अननुबन्धित्वस्य तद्वाच्यत्वं लिङ्गादिवाच्यत्वं न, बलवदनिष्ठ अननुबन्धित्वे लिङ्गादेः शक्तिः न स्वीक्रियते। एवञ्च बलवदनिष्ठ अनुबन्धित्वज्ञानाभावेपि न स्वीक्रियते इत्येवम् अंशः अत्र इति। बलवदनिष्ठ अननुबन्धित्वे शक्तिस्वीकारः व्यर्थः इत्यंशः एतावता प्रतिपादितः अस्ति। अग्रे तावत् इतोपि दूषणानि आपाद्यन्ते, तत् अग्रिमकक्षायां भवतु। नमस्कारः।